Namaste devotees. It is Vrishab Sankranti today. As this Vrishab Sankranti has come on Thursday, today let's listen to Sri Guru Datta Mantra. The name of this mantra is Sri Dattatreya Stavaraja Mantra, and this mantra is taken from Sri Rudrayamala. By listening to this mantra on this auspicious day, difficulties will be destroyed. Benefits similar to performing 1000 Ashwamedha Yajna will be obtained. Enormous wealth will be obtained and sins will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम् ये तत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेध सहस्राणि माता पित्र प्रपोषणम्
एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् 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 एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम्
एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम्
एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम्
एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रपोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम्